अथ शिवमहिम्नस्तोत्रं श्रीगणेशाय नमः पुष्पदन्तोवाच महिम्नः पारन्ते परमविदुषो यदसदृशे स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त वै गिरः अथ वाच्यः सर्वमतिपरिणामावधिगृह्णन् मा ममाप्येषत्रे हरनिरपवादः परिकरः अतीतः पन्थानां तव च वाङ्मनसयो रतद्याव्रत्यायं चकितमविदत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविद्गुणकस्य विषयः पदेतवर्वाचीने पतति न मनः कस्य न वचः मधुस्फीतावाचः पर मम व्रतं निर्मितवतस्तव ब्रह्मन् किं वा गपिसुरगुरोर्विस्मयपदं मम द्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थे अस्मिन् पुरमथनबुद्धर्वयवस्थितां तवेश्वर्यं यत्तज् जगदुदयरक्षाप्लरयक्रयैव त्रा, स्तुभ्यस्तां तृषगुणभिन्ना सुतनुषुम् अभव्यानामस्मिन् वरदरमणीयामरमणिं विहान्तं व्याक्रोशे विदा दतो ये के जड़ दिया किमी हा किम काया सखलु किमो पायस्त्रिभुवनं किमादारो धाता स्रजते इति जम तवेश अतः अतर अतर्येश्वर्ये त्वनवसरदुस्थो हतदियः अयम काश्चेन मुखरयति मोहाय जगतः अजन्मानो लोकाः अपि जगता मधिष्ठातारं किं भवविधिर्नादृत्य भवति अनिशोवा कुरुयात भुवन जनने कह परिकरो यतो मंदस्त माम प्र यमरवर संशेरत इमे त्रहि साख्यम योगह पशुपतिमतम वैष्णवमिति प्रविन्ने प्रस्थने परमिद मद पाथमिति च रुचीनां वे चिद्र्य द्रसुकुटिलनानापतजुषां नृणामेको गम्यस्तवमसि पयसामर्णव इव महोक्षखटभाङ्गं परशुरजिनं भस्मपणिनः कपालं चेति यत् तव वरदतन्त्रोपकरणम् सुरास्तामता मृदधिम ददतु भवद प्रोप्राणिहेता नहि स्वत्मारम विषयम ब्रग तृष्णां ब्रह्मयति ध्रुवाम काश्चित सर्वम सकलम परस्त व ध्रुवमिदं परो ध्रुव्या ध्रुवे जगति गदति व्यस्त विषये समस्ते अप्येतस्मिन् पुरमथन् तैर् पुथ पुरमथन तैर्विस्मित इव स्तुवन् जिह् न खलु ननु द्रष्टा मुखर तां तवैश्वर्यं यत्नाद् यदुपरिविरचिर्हरिरधः परिच्छेतो याता वनल मनल स्कंध वपुषः ततो भक्ति श्रद्धा वर गुरु भणद भ्याम गे ऋष्यत स्वयंतस्ते कि मनोरर्थे न फलति अयथ नाद पाद्य त्रिभुवन नमवे रव्यतिकरम दशास्यो यद्बाहु नभ्रतरणखण्डोपरवशान् शिरपद्मश्रेणी रचितचरणं बोरुहबलेः स्थिरा यास्त्वद्भक्ते त्रिपुरहरविस्फोर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारम्भुजमनम् केलासे वद दिवसतो विक्रमयत ह अलभ्या पाताले अप्यल सचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासीद् ध्रुवमुपचितो मुह्यति खलः यद्रिं सूत्राम्णो वरदपरमोचैरपि सति मदश्चक्रीबाणः परिजनविधेयस्त्रिभुवनः नतच्चित्रान्तस्मिन् वरिवसीतरितवचरणयोर्न कस्यान्ते भवति शिरसस्तवैयवनतिः काण्डब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्याया सिद्धयस्त्रिनयनविषं संव्रतव्रतः सकलमाशः कण्ठे तव न कुरुते विकारो अपि श्लाघ्य भुवन भय भांग व्यासिनः असिvarthetaarneव पचितपि सदेवा सुरनरे निवर्तन्ते नित्यं जगति जईनो यस्य विशिखा सपश्यन निशत्वं मित्रसुर मरः स मर्तव्ययात्मा नहि विशुपथ्यः परिभवः महीपादाघाताद् व्रजति सहसां सयपदं पदं, पदं विष्णोर्भ्राम्यद् भुज परिगरुग्रग्रहणं मुहुद् मुहुर्दर्मुहर्दयोर् दोस्थ यम यात येनि व्रत जटा ताड़ि तत्रटा जगत् द्रक्षाये तम् नटसीनानुवामे व विभुतम् व्यद्ध्व्यापी तारा गणगुणित फेनो दमरुचि प्रवाहो वाराम्यः प्रशातालबुद्राश्चतः सिरसि सिद्धे जगद्वीपाकारं जलदिवलयं तेन कृतमित्यनेनेवननेयं नतं महिमदेव्यां तव वपुः रथः क्षोणीयन्तां धनुरथो रथाङ्गे चन्द्रार्को रथचरणपाणिः शर इति दिदक्षोस्ते कोयम त्रिपुर तृणमांडम बर विदर विधेय कीड़ा न खलु परतंत्र प्रबुदीय हरिस्ते सहस्रम कमल बलिमादाय पदयोर यदे कोने निजमुदहरण नेत्र यतो भक्त्युद्रेकः परिणति मशोचक्रवपुषं त्रयाणां त्रिपुरहर त्रिपुरहरजागर्ति जगतां क्रतो सूक्ते जाग्रत् वमसि फलयोगे पकर्म वकर्मप्रदस्त्वं फलति पुरुषाराधनमृतिम् अतस्त्वं संप्रेक्ष्य क्रतुसुफलदानप्रतिभुवं श्रुतोश्रद्धां बध्वा दृढि दृढपरिकरकर्मसु जनः क्रिया दक्षोः दक्षः क्र क्रतुपतिरधिशस्तनुभ्रता मृषि अणामातव्यज्यम् शरणदशदस्यः सुरगणाः क्रतुभ्रशभ्रंशस्तवत्तः क्रतुफलविधानाभ्यसनिनो ध्रुवं कर्तुः श्रद्धा विदुरमविचाराय हिमखाः प्रजानाथं नाथ प्रसभमविकं स्वान्दुहितरम् गतं रोहिदभूतं रिमयषुमश्चं धनुष्पाणैर्यातं दिवमपि सपत्राकृतमुममं त्रिसन्ध्यम् त्रिशन्तं तेद्यापि प्रदति न मृगव्यादरवस स्वलावण्याशंसा द्रतदनुशमन्नाय तृणवत् पुरः प्लष्टं दृष्ट्वा पुरमतनपुष्पायुधमपि यदि स्तॄणां देवि यमनिरतदेहार्दघटना दवेति तमामधतवरदमुग्धायुवतय शंशानेष्व क्रीडास्मरपिशाचः सहचरं किताबस्मालेपः सृगपि न करोटिपरिकरं मङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स मर्ततॄणं वरदपरमं मङ्गलमसि मनः प्रत्यचिते सविधमवधायात्तमरुतः प्रहर्षद्रोमाणः प्रमदसलिलोत्सङ्गीतिदृशं यदा लोक्याह्लादं हदैव निमज्जामृतमये ददत्यं तस्तत्त्वं किमपि भवान् તમર્ક સ્વ સોમસ્મસિ પવન સ્વ હુતવહસ્માપ સ્વ્યો વુદરણીરાત્મા પરીછિન્નામ પરીણતા વિવ્રતું ગિરં ન વિદમસ્તત્વિહુ યત્સી त्रयित्रिस्तोव्रतेस्त्रिभुवनमथो त्रीनपिसुरा नकाराद्यैर्वर्णेस्त्रिभिरभिदधृतीर्नविकृतिं तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तव्यस्तं त्वां शरणदगृणात्योमिति पदम् बाबा शार्वो रुद्रह पशुपति रथो ग्रहश महाम तथा भीमेशाने वितियदभिता नाष्टकमिनां नमोष्मीन प्रत्यकम् प्रविचरति देव श्रुतिरपि प्रियायस्मे दामने प्रविहित नमास्यो अस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोधिष्ठाय मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वमस्मे ते तदिदमिति शर्वाय च नमः बहलरजसे भवाय नमो नमः प्रबल से तत्संहारे हराय नमो नमः जनसुखकृते दिक्तो मृडाय नमो नमः ब्रह्मसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशप्रापरिणतिचेतः क्लेशवेश्यं क्वचेदं क्व च तव गुणसीमो लङ्गिनी शश्वद्रद्धिः इति चकितमन्दे कृत्यमां भक्तिरादाद् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमस्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी लिखति अधिगृहीत्वा शारदा सर्वकालं तदपि तव गुणानां मीषपारं न यातिम् असुरसूरमुनीन्द्रैर्चित आशुर मौलैरग्रथितगुणमिम निर्गुणस्ेस्यम सकलगणवरिष्ठ पुष्पंताधानो ुचिमलगुवृत्ते स्त्रोत्रेत्र चकारह अहरहर मध्यम दुर्जटेस्ोत्रेत पढ़ति परम भक् शुद्ध चि शिवलोके सबती शिवलोक रुद्रतु्यस्तताचुरधनायु पुत्र मीर्तिमा महिषान्ना देव महिमो न प्रस्तुति अघोरा न परो मंत्रो नास्त गुरो पर दीक्षा दपस्थ्य ज्ञान यागादिक क्रिया महिमन स्तव पाठ से कला नर्हंती षोड़शी कुसुमदशन तो नाम सर्वगंधर्वराज शिशु शश शिशु शशधर मौलर्देवेव दास स गुरु निज महिमनो भ्रष्ट एवाशरोषात तव नीदम काशी दिव्यदिव्यं महिम्नां सुरवरमुनिपूज्यं स्वर्गमोक्षे कहेतुं पठति यदि मनुष्यः प्लाञ्जलनिर्नान्यचेताहं व्रजति शिवसमीपं किन्नरे स्तूयमानः स तवनमिदमोघं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलविषहरेण हरप्रियेण काण्ठस्थितेन न समाहितेन सुप्रीणितो भवति भूतपतेर्महेश इत्येषामं मयि पूज्य श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः इति पुष्पदन्तगन्धर्वराजविरचितं श्री शिवमहिम्नस्तोत्रं मह श्रीजम्बापुणमस्तु